अथ श्रीराधास्तोत्रम्। स्तोत्रं च सामवेदोक्तं प्रपठेद्भक्तिपूर्वकं। राधा रासेश्वरी रम्या परमा च परात्मनः। रासोद्भवा कृष्णकान्ता कृष्णवक्षस्थलस्थिता। कृष्णप्राणाधिदेवी च महाविष्णुप्रसूरपि। सर्वथा विष्णुमाया च सत्या सत्या सनातनी। ब्रह्मस्वरूपा परमा निर्लिप्ता निर्गुणा परा। वृन्दावने सा विजया यमुना तटनिवासिनी। गोलोकवासिनी गोपी गोपी सा गोपमातृका। सानन्दा परमानन्दा नन्दनन्दनकामिनी। वृषभानुसुता शान्ता कान्ता पूर्णतमस्य च। काम्या कलावती कन्या तीर्थपूता सती निभा। सप्तत्रिंशच्च नामानि वेदोक्तानि शुभानि च। सारभूतानि पुण्यानि सर्वनामसु नारद। यः पठेत् संयतः शुद्धो विष्णुभक्तो जितेन्द्रियः। इह वै निश्चलां भक्तिं लब्ध्वा याति हरेः पदम्। हरिं भक्तिं हरेदस्मिन् लभते नात्र संशयः। भक्तो लक्षजपेनैव स्तोत्रसिद्धिर्भवेद्ध्रुवम्। स्तोत्रस्मरणमात्रेण जीवन्मुक्तो भवेन्नरः। पदे पदे स्वमेधस्य लभते निश्चितं फलम्। कोटिजन्मार्जितात् पापात् ब्रह्महत्या सतादपि। स्तोत्रस्मरणमात्रेण मुच्यते नात्र संशयः। मृतवन्ध्या काकवन्ध्या महावन्ध्या प्रसूयते। शृणोति वर्षमेकं या शुद्धा स्निग्धान्न भोजनी। शृणोति मासमेकं यः सर्वाभीष्टं लभेन्नरः। सामवेदे कुमारं तमित्याह कमलोद्भवः। स्तोत्रं च सामवेदोक्तं प्रपठेद्भक्तिपूर्वकम्। राधा रासेश्वरी रम्या परमा च परात्मनः। रासोद्भवा कृष्णकान्ता कृष्णवक्षस्थलस्थिता। कृष्णप्राणाधिदेवी च महाविष्णुप्रसूरपि। सर्वथा विष्णुमाया च सत्या सत्या सनातनी। ब्रह्मस्वरूपा परमा निर्लिप्ता निर्गुणा परा। वृन्दावने सा विजया यमुना तटनिवासिनी। गोलोकवासिनी गोपी गोपी सा गोपमातृका। सानन्दा परमानन्दा नन्दनन्दनकामिनी। वृषभानुसुता शान्ता कान्ता पूर्णतमस्य च। काम्या कलावती कन्या तीर्थपूता सती निभा। सप्तत्रिंशच्च नामानि वेदोक्तानि शुभानि च। सारभूतानि पुण्यानि सर्वनामसु नारद। यः पठेत् संयतः शुद्धो विष्णुभक्तो जितेन्द्रियः। इह वै निश्चलां भक्तिं लब्ध्वा याति हरेः पदम्। हरिं भक्तिं हरेदस्मिन् लभते नात्र संशयः। भक्तो लक्षजपेनैव स्तोत्रसिद्धिर्भवेद्ध्रुवम्। स्तोत्रस्मरणमात्रेण जीवन्मुक्तो भवेन्नरः। पदे पदे स्वमेधस्य लभते निश्चितं फलम्। कोटिजन्मार्जितात् पापात् ब्रह्महत्या सतादपि। स्तोत्रस्मरणमात्रेण मुच्यते नात्र संशयः। मृतवन्ध्या काकवन्ध्या महावन्ध्या प्रसूयते। शृणोति वर्षमेकं या शुद्धा स्निग्धान्न भोजनी। शृणोति मासमेकं यः सर्वाभीष्टं लभेन्नरः। सामवेदे कुमारं तमित्याह कमलोद्भवः। स्तोत्रं च सामवेदोक्तं प्रपठेद्भक्तिपूर्वकम्। राधा रासेश्वरी रम्या परमा च परात्मनः। रासोद्भवा कृष्णकान्ता कृष्णवक्षस्थलस्थिता। कृष्णप्राणाधिदेवी च महाविष्णुप्रसूरपि। सर्वथा विष्णुमाया च सत्या सत्या सनातनी। ब्रह्मस्वरूपा परमा निर्लिप्ता निर्गुणा परा। वृन्दावने सा विजया यमुना तटनिवासिनी गोलोकवासिनी गोपी गोपी सा गोपमातृका। सानन्दा परमानन्दा नन्दनन्दनकामिनी वृषभानुसुता शान्ता कान्ता पूर्णतमस्य च। काम्या कलावती कन्या तीर्थपूता सती निभा। 37 नामानि वेदोक्तानि शुभानि च सारभूतानि पुण्यानि सर्वनामसु नारद। यः पठेत् संयतः शुद्धो विष्णुभक्तो जितेन्द्रियः इह वै निश्चलां भक्तिं लब्ध्वा याति हरेः पदम्। हरिं भक्तिं हरेदस्मिन् लभते नात्र संशयः। भक्तो लक्षजपेनैव स्तोत्रसिद्धिर्भवेद्ध्रुवम्। स्तोत्रस्मरणमात्रेण जीवन्मुक्तो भवेन्नरः। पदे पदे स्वमेधस्य लभते निश्चितं फलम्। कोटिजन्मार्जितात् पापात् ब्रह्महत्या सतादपि स्तोत्रस्मरणमात्रेण मुच्यते नात्र संशयः। मृतवन्ध्या काकवन्ध्या महावन्ध्या प्रसूयते। शृणोति वर्षमेकं या शुद्धा स्निग्धान्न भोजनी। शृणोति मासमेकं यः सर्वाभीष्टं लभेन्नरः। सामवेदे कुमारं तमित्याह कमलोद्भवः। स्तोत्रं च सामवेदोक्तं प्रपठेद्भक्तिपूर्वकम्। राधा रासेश्वरी रम्या परमा च परात्मनः। रासोद्भवा कृष्णकान्ता कृष्णवक्षस्थलस्थिता। कृष्णप्राणाधिदेवी च महाविष्णुप्रसूरपि। सर्वथा विष्णुमाया च सत्या सत्या सनातनी। ब्रह्मस्वरूपा परमा निर्लिप्ता निर्गुणा परा। वृन्दावने सा विजया यमुना तटनिवासिनी गोलोकवासिनी गोपी गोपी सा गोपमातृका। सानन्दा परमानन्दा नन्दनन्दनकामिनी वृषभानुसुता शान्ता कान्ता पूर्णतमस्य च। काम्या कलावती कन्या तीर्थपूता सती निभा। 37 नामानि वेदोक्तानि शुभानि च सारभूतानि पुण्यानि सर्वनामसु नारद। यः पठेत् संयतः शुद्धो विष्णुभक्तो जितेन्द्रियः इह वै निश्चलां भक्तिं लब्ध्वा याति हरेः पदम्। हरिं भक्तिं हरेदस्मिन् लभते नात्र संशयः। भक्तो लक्षजपेनैव स्तोत्रसिद्धिर्भवेद्ध्रुवम्। स्तोत्रस्मरणमात्रेण जीवन्मुक्तो भवेन्नरः। पदे पदे स्वमेधस्य लभते निश्चितं फलम्। कोटिजन्मार्जितात् पापात् ब्रह्महत्या सतादपि स्तोत्रस्मरणमात्रेण मुच्यते नात्र संशयः। मृतवन्ध्या काकवन्ध्या महावन्ध्या प्रसूयते। शृणोति वर्षमेकं या शुद्धा स्निग्धान्न भोजनी। शृणोति मासमेकं यः सर्वाभीष्टं लभेन्नरः। सामवेदे कुमारं तमित्याह कमलोद्भवः। स्तोत्रं च सामवेदोक्तं प्रपठेद्भक्तिपूर्वकम्। राधा रासेश्वरी रम्या परमा च परात्मनः। रासोद्भवा कृष्णकान्ता कृष्णवक्षस्थलस्थिता। कृष्णप्राणाधिदेवी च महाविष्णुप्रसूरपि। सर्वथा विष्णुमाया च सत्या सत्या सनातनी। ब्रह्मस्वरूपा परमा निर्लिप्ता निर्गुणा परा। वृन्दावने सा विजया यमुना तटनिवासिनी गोलोकवासिनी गोपी गोपी सा गोपमातृका। सानन्दा परमानन्दा नन्दनन्दनकामिनी वृषभानुसुता शान्ता कान्ता पूर्णतमस्य च। काम्या कलावती कन्या तीर्थपूता सती निभा। 37 नामानि वेदोक्तानि शुभानि च सारभूतानि पुण्यानि सर्वनामसु नारद। यः पठेत् संयतः शुद्धो विष्णुभक्तो जितेन्द्रियः इह वै निश्चलां भक्तिं लब्ध्वा याति हरेः पदम्। हरिं भक्तिं हरेदस्मिन् लभते नात्र संशयः। भक्तो लक्षजपेनैव स्तोत्रसिद्धिर्भवेद् ध्रुवम्। स्तोत्रस्मरणमात्रेण जीवन्मुक्तो भवेन्नरः। पदे पदे स्वमेधस्य लभते निश्चितं फलम्। कोटिजन्मार्जितात् पापात् ब्रह्महत्यासतादपि स्तोत्रस्मरणमात्रेण मुच्यते नात्र संशयः। मृतवन्ध्या काकवन्ध्या महावन्ध्या प्रसूयते। शृणोति वर्षमेकं या शुद्धा स्निग्धान्न भोजनी। शृणोति मासमेकं यः सर्वाभीष्टं लभेन्नरः। सामवेदे कुमारं तमित्याह कमलोद्भवः। स्तोत्रं च सामवेदोक्तं प्रपठेद्भक्तिपूर्वकम्। राधा रासेश्वरी रम्या परमा च परात्मनः। रासोद्भवा कृष्णकान्ता कृष्णवक्षस्थलस्थिता। कृष्णप्राणाधिदेवी च महाविष्णुप्रसूरपि। सर्वथा विष्णुमाया च सत्या सत्या सनातनी। ब्रह्मस्वरूपा परमा निर्लिप्ता निर्गुणा परा। वृन्दावने सा विजया यमुना तटनिवासिनी। गोलोकवासिनी गोपी गोपी सा गोपमातृका। सानन्दा परमानन्दा नन्दनन्दनकामिनी। वृषभानुसुता शान्ता कान्ता पूर्णतमस्य च। काम्या कलावती कन्या तीर्थपूता सती निभा। 37 नामानि वेदोक्तानि शुभानि च सारभूतानि पुण्यानि सर्वनामसु नारद। यः पठेत् संयतः शुद्धो विष्णुभक्तो जितेन्द्रियः इह वै निश्चलां भक्तिं लब्ध्वा याति हरेः पदम्। हरिं भक्तिं हरेदस्मिन् लभते नात्र संशयः। भक्तो लक्षजपेनैव स्तोत्रसिद्धिर्भवेद् ध्रुवम्। स्तोत्रस्मरणमात्रेण जीवन्मुक्तो भवेन्नरः। पदे पदे स्वमेधस्य लभते निश्चितं फलम्। कोटिजन्मार्जितात् पापात् ब्रह्महत्यासतादपि स्तोत्रस्मरणमात्रेण मुच्यते नात्र संशयः। मृतवन्ध्या काकवन्ध्या महावन्ध्या प्रसूयते। शृणोति वर्षमेकं या शुद्धा स्निग्धान्न भोजनी। शृणोति मासमेकं यः सर्वाभीष्टं लभेन्नरः। सामवेदे कुमारं तमित्याह कमलोद्भवः। स्तोत्रं च सामवेदोक्तं प्रपठेद्भक्तिपूर्वकम्। राधा रासेश्वरी रम्या परमा च परात्मनः। रासोद्भवा कृष्णकान्ता कृष्णवक्षस्थलस्थिता। कृष्णप्राणाधिदेवी च महाविष्णुप्रसूरपि। सर्वथा विष्णुमाया च सत्या सत्या सनातनी। ब्रह्मस्वरूपा परमा निर्लिप्ता निर्गुणा परा। वृन्दावने सा विजया यमुना तटनिवासिनी। गोलोकवासिनी गोपी गोपी सा गोपमातृका। सानन्दा परमानन्दा नन्दनन्दनकामिनी। वृषभानुसुता शान्ता कान्ता पूर्णतमस्य च। काम्या कलावती कन्या तीर्थपूता सती निभा। 37 नामानि वेदोक्तानि शुभानि च सारभूतानि पुण्यानि सर्वनामसु नारद। यः पठेत् संयतः शुद्धो विष्णुभक्तो जितेन्द्रियः इह वै निश्चलां भक्तिं लब्ध्वा याति हरेः पदम्। हरिं भक्तिं हरेदस्मिन् लभते नात्र संशयः। भक्तो लक्षजपेनैव। स्तोत्रसिद्धिर्भवेद्ध्रुवं स्तोत्रस्मरणमात्रेण जीवन्मुक्तो भवेन्नरः। पदे पदे स्वमेधस्य लभते निश्चितं फलं कोटिजन्मार्जितात् पापात् ब्रह्महत्या सतादपि स्तोत्रस्मरणमात्रेण मुच्यते नात्र संशयः। मृतवन्ध्या काकवन्ध्या महावन्ध्या प्रसूयते शृणोति वर्षमेकं या शुद्धा स्निग्धान्न भोजनी शृणोति मासमेकं यः सर्वाभीष्टं लभेन्नरः। सामवेदे कुमारं तमित्याह कमलोद्भवः। स्तोत्रं च सामवेदोक्तं प्रपठेद्भक्तिपूर्वकं राधा रासेश्वरी रम्या परमा च परात्मनः। रासोद्भवा कृष्णकान्ता कृष्णवक्षस्थलस्थिता कृष्णप्राणाधिदेवी च महाविष्णुप्रसूरपि सर्वथा विष्णुमाया च सत्या सत्या सनातनी ब्रह्मस्वरूपा परमा निर्लिप्ता निर्गुणा परा। वृन्दावने सा विजया यमुना तटनिवासिनी गोलोकवासिनी गोपी गोपी सा गोपमातृका सानन्दा परमानन्दा नन्दनन्दनकामिनी वृषभानुसुता शान्ता कान्ता पूर्णतमस्य च काम्या कलावती कन्या तीर्थपूता सती निभा। 37 नामानि वेदोक्तानि शुभानि च सारभूतानि पुण्यानि सर्वनामसु नारद। यः पठेत् संयतः शुद्धो विष्णुभक्तो जितेन्द्रियः इह वै निश्चलां भक्तिं लब्ध्वा याति हरेः पदम्। हरिं भक्तिं हरेदस्मिन् लभते नात्र संशयः। भक्तो लक्षजपेनैव स्तोत्रसिद्धिर्भवेद्ध्रुवं स्तोत्रस्मरणमात्रेण जीवन्मुक्तो भवेन्नरः। पदे पदे स्वमेधस्य लभते निश्चितं फलं कोटिजन्मार्जितात् पापात् ब्रह्महत्या सतादपि स्तोत्रस्मरणमात्रेण मुच्यते नात्र संशयः। मृतवन्ध्या काकवन्ध्या महावन्ध्या प्रसूयते शृणोति वर्षमेकं या शुद्धा स्निग्धान्न भोजनी शृणोति मासमेकं यः सर्वाभीष्टं लभेन्नरः। सामवेदे कुमारं तमित्याह कमलोद्भवः। स्तोत्रं च सामवेदोक्तं प्रपठेद्भक्तिपूर्वकं राधा रासेश्वरी रम्या परमा च परात्मनः। रासोद्भवा कृष्णकान्ता कृष्णवक्षस्थलस्थिता कृष्णप्राणाधिदेवी च महाविष्णुप्रसूरपि सर्वथा विष्णुमाया च सत्या सत्या सनातनी ब्रह्मस्वरूपा परमा निर्लिप्ता निर्गुणा परा। वृन्दावने सा विजया यमुना तटनिवासिनी गोलोकवासिनी गोपी गोपी सा गोपमातृका सानन्दा परमानन्दा नन्दनन्दनकामिनी वृषभानुसुता शान्ता कान्ता पूर्णतमस्य च काम्या कलावती कन्या तीर्थपूता सती निभा। 37 नामानि वेदोक्तानि शुभानि च सारभूतानि पुण्यानि सर्वनामसु नारद। यः पठेत् संयतः शुद्धो विष्णुभक्तो जितेन्द्रियः इह वै निश्चलां भक्तिं लब्ध्वा याति हरेः पदम्। हरिं भक्तिं हरेदस्मिन् लभते नात्र संशयः। भक्तो लक्षजपेनैव स्तोत्रसिद्धिर्भवेद्ध्रुवं स्तोत्रस्मरणमात्रेण जीवन्मुक्तो भवेन्नरः। पदे पदे स्वमेधस्य लभते निश्चितं फलं कोटिजन्मार्जितात् पापात् ब्रह्महत्या सतादपि स्तोत्रस्मरणमात्रेण मुच्यते नात्र संशयः। मृतवन्ध्या काकवन्ध्या महावन्ध्या प्रसूयते शृणोति वर्षमेकं या शुद्धा स्निग्धान्न भोजनी शृणोति मासमेकं यः सर्वाभीष्टं लभेन्नरः। सामवेदे कुमारं तमित्याह कमलोद्भवः। स्तोत्रं च सामवेदोक्तं प्रपठेद्भक्तिपूर्वकं। राधा रासेश्वरी रम्या परमा च परात्मनः। रासोद्भवा कृष्णकान्ता कृष्णवक्षस्थलस्थिता। कृष्णप्राणाधिदेवी च महाविष्णुप्रसूरपि। सर्वथा विष्णुमाया च सत्या सत्या सनातनी। ब्रह्मस्वरूपा परमा निर्लिप्ता निर्गुणा परा। वृन्दावने सा विजया यमुना तटनिवासिनी। गोलोकवासिनी गोपी गोपी सा गोपमातृका। सानन्दा परमानन्दा नन्दनन्दनकामिनी। वृषभानुसुता शान्ता कान्ता पूर्णतमस्य च। काम्या कलावती कन्या तीर्थपूता सती निभा। 37 नामानि वेदोक्तानि शुभानि च। सारभूतानि पुण्यानि सर्वनामसु नारद। यः पठेत् संयतः शुद्धो विष्णुभक्तो जितेन्द्रियः। इह वै निश्चलां भक्तिं लब्ध्वा याति हरेः पदम्। हरिं भक्तिं हरेदस्मिन् लभते नात्र संशयः। भक्तो लक्षजपेनैव स्तोत्रसिद्धिर्भवेद् ध्रुवम्। स्तोत्रस्मरणमात्रेण जीवन्मुक्तो भवेन्नरः। पदे पदे स्वमेधस्य लभते निश्चितं फलम्। कोटिजन्मार्जितात् पापात् ब्रह्महत्या सतादपि। स्तोत्रस्मरणमात्रेण मुच्यते नात्र संशयः। मृतवन्ध्या काकवन्ध्या महावन्ध्या प्रसूयते। शृणोति वर्षमेकं या शुद्धा स्निग्धान्न भोजनी। शृणोति मासमेकं यः सर्वाभीष्टं लभेन्नरः। सामवेदे कुमारं तमित्याह कमलोद्भवः। स्तोत्रं च सामवेदोक्तं प्रपठेद्भक्तिपूर्वकम्। राधा रासेश्वरी रम्या परमा च परात्मनः। रासोद्भवा कृष्णकान्ता कृष्णवक्षस्थलस्थिता। कृष्णप्राणाधिदेवी च महाविष्णुप्रसूरपि। सर्वथा विष्णुमाया च सत्या सत्या सनातनी। ब्रह्मस्वरूपा परमा निर्लिप्ता निर्गुणा परा। वृन्दावने सा विजया यमुना तटनिवासिनी। गोलोकवासिनी गोपी गोपी सा गोपमातृका। सानन्दा परमानन्दा नन्दनन्दनकामिनी। वृषभानुसुता शान्ता कान्ता पूर्णतमस्य च। काम्या कलावती कन्या तीर्थपूता सती निभा। 37 नामानि वेदोक्तानि शुभानि च। सारभूतानि पुण्यानि सर्वनामसु नारद। यः पठेत् संयतः शुद्धो विष्णुभक्तो जितेन्द्रियः। इह वै निश्चलां भक्तिं लब्ध्वा याति हरेः पदम्। हरिं भक्तिं हरेदस्मिन् लभते नात्र संशयः। भक्तो लक्षजपेनैव स्तोत्रसिद्धिर्भवेद् ध्रुवम्। स्तोत्रस्मरणमात्रेण जीवन्मुक्तो भवेन्नरः। पदे पदे स्वमेधस्य लभते निश्चितं फलम्। कोटिजन्मार्जितात् पापात् ब्रह्महत्या सतादपि। स्तोत्रस्मरणमात्रेण मुच्यते नात्र संशयः। मृतवन्ध्या काकवन्ध्या महावन्ध्या प्रसूयते। शृणोति वर्षमेकं या शुद्धा स्निग्धान्न भोजनी। शृणोति मासमेकं यः सर्वाभीष्टं लभेन्नरः। सामवेदे कुमारं तमित्याह कमलोद्भवः। इति नारद पाञ्चरात्रे ज्ञानामृतसारे द्वितीयरात्रौ शिवनारद संवादे भक्तिज्ञानकथने श्री राधास्तोत्रं सम्पूर्णम्।